कविम् कविम् कवीनाम् कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजम् ब्रह्मणाम् ज्येष्ठराजमिति ज्येष्ठा राजम् ब्रह्मणाम् ब्रह्मणः ब्रह्मणस्पते पत आनः न शृण्वन् शृण्वन्नोतिभिः ऊतिभिः सीदा ऊतिभिरित्यूतिभिः सीदसादनम् सादनमिति सादनम् मयो भूर्वातः मयो भूरिति मयः भूः वातो अभिवातु वातुस्राः उस्रा ऊर्जस्वतीः ऊर्जस्वतीरोषधीः ओषधीरा आरिषन्ताम् रिषन्तामिति रिषन्ताम् पीवस्वतीर्जीवधन्याः जीवधन्याः पिबन्तु जीवधन्या इति जीवाधन्याः पिबन्त्ववसाय अवसाय पद्वते अवसायेत्यवसाय पद्वते रुद्रा पद्वत इति पद्वते रुद्रमृडा मृडेति मृडा याः सरूपाः सरूपा विरूपाः सरूपा इति सा रूपाः विरूपा एकरूपाः विरूपा इति विरूपाः एकरूपा यासाम् एकरूपा इत्येका रूपाः यासामग्निः अग्निरिष्ट्या इष्ट्या नामानि नामानि वेद वेदेति वेद या अङ्गिरसः अङ्गिरसस्तपसा तपसेह इह चक्रुः चक्रुस्ताभ्यः ताभ्यः पर्जन्या पर्जन्यमहि महि शर्म शर्म यच्छ यच्छेति यच्छ या देवेषु देवेषु तनुवम् तनुवमैरयन्त ऐरयन्त यासाम् यासागुं सोमः सोमो विश्वा विश्वारूपाणि रूपाणि वेद वेदेति वेद ता अस्मभ्यम् अस्मभ्यं वयसा अस्मभ्यमित्यस्माभ्यम् पयसा पिन्वमानाः पिन्वमानाः प्रजावतीः प्रजावतीरिन्द्र प्रजावतीरिति प्रजावतीः इन्द्रगोष्ठे गोष्ठे रिरीहि गोष्ठ इति गोष्ठे रिरीहीति रिरीहि प्रजापतिर्मह्यम् प्रजापतिरिति प्रजापतिः मह्यमेताः एतारराणः रराणो विश्वैः विश्वैर्देवैः देवैः पितृभिः पितृभिः संविदानः पितृभिरिति पितृभिः संविदान इति संविदानः शिवाः सतीः सतीरुप उपनः नो गोष्ठम् गोष्ठमा गोष्ठ। प्रजयेति प्राजया सगो सदेम सदेमेति सदेम इह धृतिः स्वाहा स्वाहेह इह विधृतिः स्वाहा विधृतिरिति विधृतिः स्वाहेह इह रन्तिः स्वाहा स्वाहेह इह रमतिः स्वाहा स्वाहा महीमु ऊषु सुत्रामाणम् सुत्रामाणमिति सूत्रामाणम् किग्स्वित् स्विदासीत् आसीत् पूर्वचित्तिः किम् पूर्वचित्तिरिति पूर्वाचित्तिः किग्स्वित् स्विदासीत् आसीत् बृहद्वयः वय इति वयः किग्स्वित् स्विदासीत् आसीत् पिशङ्गिला किम् किग्स्वित् स्विदासीत् आसीत् पिलिप्पिलेति पिलिप्पिला द्यौरासीत् आसीत् पूर्वचित्तिरश्वः पूर्वचित्तिरिति पूर्वाचित्तिः अश्व आसीत् बृहद्वयः वय इति वयः रात्रिरासीत् आसीत् पिशङ्गिलाभिः अविरासीत् आसीत् पिलिप्पिलेति पिलिप्पिला कस्वित् स्विदेकाकी एकाकी चरति कः कौ उस्वित् स्विज्जायते जायते पुनः पुनरिति पुनः किग्स्वित् स्विद्धिमस्य भेषजम् घुम् किग्स्वित् स्विदावपनम् आवपनम् महत् आवपनमित्यावपनम् महदिति महत् सूर्य एकाकी चरति चन्द्रमाः जायते पुनः पुनरिति पुनः अग्निर्हिमस्य भेषजम् भूमिरावपनम् आवपनम् महत् आवपनमित्यावपनम् महदिति महत् पृच्छामि त्वा परमन्तम् अन्तम् पृथिव्याः पृच्छामि त्वा भुवनस्य नाभिमिति नाभिम् पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः परमम् व्योमेति ओम वेदिमाहुः आहुः परमन्तम् अन्तम् पृथिव्या यज्ञमाहुः आहुर्भुवनस्य नाभिमिति नाभिम् सोममाहुः आहुर्वृष्णः अश्वस्य रेतो ब्रह्मैव एव वाचः परमम् व्योमेति ओम अम्बे अम्बाली अम्बाल्यम्बिके अम्बिके नमा मानयति नयति कः कश्चन चनेति चन ससस्यश्वकः। अश्वक इत्यश्वकः सुभगे काम्पीलवासिनी सुभग इति सुभगे काम्पीलवासिनि सुभर्गे काम्पीलवासिनीति काम्पीलवासिनी सुवर्गे लोके सुवर्ग इति सुवहागे लोके सम्प्रोर्ण्वाधाम् ऊर्ण्वाधामित्यूर्ण्वाधाम् अहमजानि अजानि गर्भधम् गर्भधमा गर्भधमिति गर्भधम् आत्वम् त्वमजासि अजासि गर्भधम् गर्भधमिति गर्भधम् तौ सह चतुरः चतुरः पदः पदः प्रसारयावहै सारयावः इति सारयावहै वृषभाम् वागुरेतोधाः रेतोधा रेतोधा इति रेतः धाः रेतो दधातु दधातूत् उत्सख्योः सख्योर्घृतम् घृतम् धेहि धेह्यञ्जिम् अञ्जिमुदञ्जिम् उदञ्जिमनु उदञ्जिमित्युतो अञ्जिम् अन्वज अजेत्यज यस्त्रीणाम् स्त्रीणाम् जीवभोजनः जीवभोजनो यः जीवभोजन इति जीवभोजनः य आसाम् आसाम् बिलधावनः बिलधावन इति बिलधावनः प्रियस्त्रीणाम् स्त्रीणामभीक्ष्यः अपीक्ष्य इत्यभीक्ष्यः य आसाम् आसाम् कृष्णे कृष्णे लक्ष्मणि लक्ष्मणि सर्दिकृतिम् परावधीत् परावधीदिति परा अवधीत् अम्बे अम्बाली अम्बाल्यम्बिके अम्बिके नमा मायभति यभति कः कश्चन चनेति चन सस्यश्वकः अश्वक इत्यश्वकः ऊर्ध्वामेनाम् एनामुत उच्छ्रयतात् श्रयताद्वेणुभारम् वेणुभारम् गिरौ वेणुभारमिति वेणुभारम् गिराविव इवेतीव अभास्याः अस्या मध्यम् मध्यमेधता एधतागुशीते शीते वाते वाते पुनन् पुनन्निव इवेतीव अम्बे अम्बाली अम्बाल्यम्बिके अम्बिके नमा मायभति यभति कः कश्चन चनेति चन सस्यश्वकः अश्वक इत्यश्वकः यद्धरिणी हरिणी यवम् यवमत्ति अत्ति न पुष्टम् पुष्टम् पशु पशुमन्यते मन्यत इति मन्यते शूद्रायत् यदर्यजारा अर्यजाराना अर्यजारेत्यर्यजारा न पोषाय पोषाय धनायति धनायतीति धनायति अम्बे अम्बाली अम्बाल्यम्बिके अम्बिके नमा मायभति यभति कः कश्चन चनेति चन सस्यश्वकः अश्वक इत्यश्वकः इयं यका यका शकुन्तिका शकुन्तिकाहलम् आहलमिति आहलमित्याहलम् इति सर्पति। सर्पतीति सर्पति। आहतम् गभे आहतमित्याहतम् गभे पसः पसोनि निजल्गुलीति जल्गुलीति धानिका धानिकेति धानिका। अम्बे अम्बाली अम्बाल्यम्बिके अम्बिकेन नमा मायभति यभति कः कश्चन चनेति चन ससस्त्यश्वकः अश्वक इत्यश्वकः। माता च ते पिता पिता च तेऽग्रम् अग्रम् वृक्षस्य वृक्षस्य रोहतः रोहत इति रोहतः। प्रसुलामि सुलामीति इति ते पिता पिता गभे गभे मुष्टिम् मुष्टिमतगोसयत् अतगोसयदित्यतगोसयत्। दधिक्रावुण्णो अकारिषम् दधिक्रावुण्ण इति दधिक्रावुण्णः अकारिषम् जिष्णोः जिष्णोरश्वस्य अश्वस्य वाजिनः वाजिन इति वाजिनः। सुरभिरः नो मुखा मुखा करत् करत् प्रणः नायुगुंषि आयुगुंषि तारिषत् तारिषदिति तारिषत्। आपो हि हिष्ठ स्थामयो भुवः मयो भुवस्ताः मयो भुव इति मयः भुवः। तानः न ऊर्जे ऊर्जे दधातन दधातनेति दधातन। महेरणाय रणाय चक्षसे चक्षस इति चक्षसे। यो वः शिवतमः शिवतमो रसः शिवतम इति शिवतमः रसस्तस्य तस्य भाजयत भाजयतेह इह नः न इति नः। उषतीरिव इव मातरः मातर इति मातरः। तस्मारम् अरङ्गमाम गमामवः वो यस्य यस्य क्षयाय क्षयाय जिन्वथा जिन्वथेति जिन्वथा। आपो जनयथा जनयथा च नः न इति नः। भूर्भुवः भुवः सुवः सुवर्वसवः वसवस्त्वा त्वाञ्जन्तु अञ्जन्तु गायत्रेण गायत्रेण छन्दसा छन्दसा रुद्राः रुद्रास्त्वा त्वाञ्जन्तु अञ्जन्तु त्रैष्टुभेन त्रैष्टुभेन छन्दसा छन्दसादित्याः आदित्यास्त्वा त्वाञ्जन्तु अञ्जन्तु जागतेन जागतेन छन्दसा छन्दसा यत् यद्वातः वातो अपः अपो अगमत् अगमदिन्द्रस्य इन्द्रस्य तनुवम् तनुवम् प्रियाम् प्रियामिति प्रियाम्। एतग्स्तोतः स्तोतरेतेन एतेन पथा पथा पुनः पुनरश्वम् अश्वमा आवर्तयासि वर्तयासि नः न इति नः। यशः यशो मम मम। गव्यायै गव्यायै गव्याया एतत् एतद्देवाः देवान्नम् अन्नमत्ता अत्तैतत् एतदन्नम् अन्नमद्धि अद्धि प्रजापते प्रजापत इति प्रजापते युञ्जन्ति ब्रध्यम् ब्रध्यमरुषम् अरुषम् चरन्तम् चरन्तम् परि परितस्थुषः तस्थुष इति तस्थुषः रोचन्ते रोचना रोचना दिवि दिवीति दिवि युञ्जन्त्यस्य अस्य काम्या काम्या हरी हरी विवक्षसा हरी इति हरी विपक्षसा रथे विपक्षसे दिवि पक्षसा रथ इति रथे शोणा धृष्णु धृष्णु नृवाहसा धृष्णु इति धृष्णु नृवाहसेति नृवाहसा केतुम् कृण्वन् कृण्वन्न केतवे अकेतवे पेशः पेशो मर्याः मर्या अपेशसे अपेशस इत्यपेशसे समुषद्भिः उषद्भिरजायथाः उषद्भिरित्युषद्भिः अजायथा इत्यजायथाः प्राणाय स्वाहा प्राणायेति प्राणाय स्वाहा व्यानाय व्यानाय स्वाहा व्यानायेति अनाय स्वाहा पानाय अपानाय स्वाहा अपानायेत्यपानाय स्वाहा स्नावभ्यः स्नावभ्यः स्वाहा स्नावभ्य इति स्नावाभ्यः स्वाहा सन्तानेभ्यः सन्तानेभ्यः स्वाहा सन्तानेभ्य इति सन्तानेभ्यः स्वाहा परिसन्तानेभ्यः परिसन्तानेभ्यः स्वाहा परिसन्तानेभ्य इति परिसन्तानेभ्यः स्वाहा पर्वभ्यः पर्वभ्यः स्वाहा पर्वभ्य इति पर्वभ्यः स्वाहा सन्धानेभ्यः सन्धानेभ्यः स्वाहा सन्धानेभ्य इति सन्धानेभ्यः स्वाहा शरीरेभ्यः शरीरेभ्यः स्वाहा स्वाहा यज्ञाय यज्ञाय स्वाहा स्वाहा दक्षिणाभ्यः दक्षिणाभ्यः स्वाहा स्वाहा सुवर्गाय सुवर्गाय स्वाहा सुवर्गायेति सुवर्गाय स्वाहा लोकाय लोकाय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा सिताय स्वाहा स्वाहा सिताय असिताय स्वाहा स्वाहाभिहिताय अभिहिताय स्वाहा अभिहितायेत्यभिहिताय स्वाहा अनभिहिताय अनभिहिताय स्वाहा अनभिहितायेत्यनभिहिताय स्वाहा युक्ताय युक्ताय स्वाहा स्वाहा युक्ताय अयुक्ताय स्वाहा स्वाहा सुयुक्ताय सुयुक्ताय स्वाहा सुयुक्तायेति सुयुक्ताय स्वाहोद्युक्ताय उद्युक्ताय स्वाहा उद्युक्तायेत्युदुक्ताय स्वाहा विमुक्ताय विमुक्ताय स्वाहा विमुक्तायेति विमुक्ताय स्वाहा प्रमुक्ताय। प्रमुक्ताय स्वाहा प्रमुक्तायेति प्रामुक्ताय स्वाहा वञ्चते वञ्चते स्वाहा स्वाहा परिवञ्चते परिवञ्चते स्वाहा परिवञ्चत इति परिवञ्चते स्वाहा नवञ्चते संवञ्चते स्वाहा संवञ्चत इति संवञ्चते स्वाहा अनुवञ्चते अनुवञ्चते स्वाहा अनुवञ्चत इत्यनुवञ्चते स्वाहोद्वञ्चते उद्वञ्चते स्वाहा उद्वञ्चत इत्युद्वञ्चते स्वाहा यते यते स्वाहा स्वाहा धावते धावते स्वाहा स्वाहा तिष्ठते तिष्ठते स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा गावो वै वा एतत् एतत् सत्रम् सत्रमासत आसता शृङ्गाः अशृङ्गाः सतीः सतीः शृङ्गाणि शृङ्गाणि नः नो जायन्ते जायन्ता इति इति कामेन कामेन तासाम् तासाम् दश दश मासाः मासा निषण्णाः निषण्णा आसन् निषण्णा इति निसन्नाः आसन्नथ अथ शृङ्गाणि शृङ्गाण्यजायन्त अजायन्त ताः ता उत् उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इत्यथ अथ यासाम् यासाम् नाजायन्त अजायन्त ताः ताः संवत्सरम् संवत्सरमाप्त्वा संवत्सरमिति संवत्सरम् आप्त्वोत् उदतिष्ठन् अतिष्ठन्नरात्स्म अरात्स्मेति इति यासाम् यासाम् चाजायन्त अजायन्त यासाम् यासाम् च न ताः ता उभयैः उभयैरुत उदतिष्ठन् अधिष्ठन्नरात्स्म अरात्स्मेति इति गोसत्रम् गोसत्रम् वै गोसत्रमिति गोसत्रम् वै संवत्सरः संवत्सरो ये संवत्सर इति संवत्सरः य एवम् एवम् विद्वागुंसः विद्वागुंसः संवत्सरम् संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्त्यना। उपयन्तीत्युपयन्ति अध्रुवन्त्येव एव तस्मात् तस्मात् तु परा वार्षिकौ मासौ मासौ पत्वा पत्वा चरति चरति सत्राभिजितम् सत्राभिजितगो हि सत्राभिजितमिति सत्रा अभिजितम् ह्यस्यै अस्यै तस्मात् तस्मात् संवत्सरसदः संवत्सरसदो यत् संवत्सरसद इति संवत्सर सदः यदा यत्किं किञ्च च गृहे गृहे क्रियते क्रियते तत् तदाप्तम् आप्तमवरुद्धम् अवरुद्धमभिजितम् अवरुद्धमित्यवरुद्धम् अभिजितम् क्रियते अभिजितमित्यभिजितम् क्रियते समुद्रम् समुद्रम् वै वा एते एते प्रप्लवन्ते प्लवन्ते ये संवत्सरम् संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्ति यः। उपयन्तीत्युपयन्ति यो वै वै समुद्रस्य समुद्रस्य पारम् पारम् न पश्यति पश्यति न वै वै सः स ततः तत उत उदेति एति संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वै समुद्रः समुद्रस्तस्य तस्यैतत् एतत् पारम् पारं यत् यदतिरात्रौ अतिरात्रौ ये अतिरात्राविद्यते रात्रौ य एवम् एवम् विद्वांसः विद्वांसः संवत्सरम् संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्त्यनार्ताः उपयन्तेत्युपायन्ति अनार्ता एव एवोदृचम् उदृचम् गच्छन्ति उदृचमित्युदो अजम् गच्छन्तीयम् इयम् वै वै पूर्वः पूर्वोऽतिरात्रः अतिरात्रोऽसौ अतिरात्र इत्यतिरात्रः असा उत्तरः उत्तरो मनः उत्तर इत्युदोत्तरः मनः पूर्वः पूर्वो वाग् वागुत्तरः उत्तरः प्राणः उत्तर इत्युदोत्तरः प्राणः पूर्वः प्राण इति प्राणः पूर्वोपानः अपान उत्तरः अपान इत्यपानः उत्तरः प्ररोधनम् उत्तर इत्युदोत्तरः प्ररोधनम् पूर्वः प्ररोधनमिति प्रारोधनम् पूर्व उदयनम् उदयनमुत्तरः उदयनमित्युतो अयनम् उत्तरो ज्योतिष्टोमः उत्तर इत्युदोत्तरः ज्योतिष्टोमो वैश्वानरः ज्योतिष्टोम इति ज्योतिः सोमः वैश्वानरोऽतिरात्रः अतिरात्रो भवति अतिरात्र इत्यतिरात्रः भवति ज्योतिः ज्योतिरेव एव पुरस्तात् पुरस्तात् दधते दधते सुवर्गस्य सुवर्गस्य लोकस्य स्वर्गस्येति सुवर्गस्य लोकस्यानुख्यात्यै अनुख्यात्यै चतुर्विकोशः अनुख्यात्या इत्यनुख्यात्यै चतुर्विकोशः प्रायणीयः चतुर्विकोश इति चतुः विकोशः प्रायणीयो भवति प्रायणीय इति प्रायणीयः भवति चतुर्विकोशतिः चतुर्विकोशतिरर्धमासाः चतुर्विकोशतिरिति चतुः विकोशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः प्रयन्तः संवत्सर इति संवत्सरः प्रयन्त एव प्रयन्त इति प्रायन्तः एव संवत्सरे संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतितिष्ठन्ति तिष्ठन्ति तस्य तस्य त्रीणि त्रीणि च शतानि शतानि षष्टिः षष्टिश्च स्तोत्रीयाः स्तोत्रीयाः तावतेः तावतेः संवत्सरस्य संवत्सरस्य रात्रयः संवत्सरस्येति संवत्सरस्य रात्रय उभे उभे एव उभेत्युभे एव संवत्सरस्य संवत्सरस्य रूपे संवत्सरस्येति संवत्सरस्य रूपे आप्नुवन्ति रूपे इति रूपे आप्नुवन्ति ते सर्गस्थित्यै सर्गस्थित्या अरिष्ट्यै सर्गस्थित्या इति संस्थित्यै अरिष्ट्या उत्तरैः उत्तरैरहोभिः। उत्तरैरित्युतोत्तरैः अहोभिश्चरन्ति अहोभिरित्यहोभिः चरन्ति षडहाः षडहा भवन्ति षडहा इति षट् अहा भवन्ति षट् षड्वै वा अतवः अतवः संवत्सरः संवत्सर ऋतुषु संवत्सर इति संवत्सरः ऋतुष्वेव एव संवत्सरे संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतितिष्ठन्ति तिष्ठन्ति गौः गौश्च चायुः आयुश्च च मध्यतः मध्यतस्तोमौ स्तोमौ भवतः भवतः संवत्सरस्य संवत्सरस्यैव संवत्सरस्येति संवत्सरस्य एव तत् तन्मिथुनम् मिथुनम् मध्यतः मध्यतो दधति दधति प्रजननाय प्रजननाय ज्योतिः प्रजननायेति प्राजननाय ज्योतिरभितः अभितो भवति भवति विमोचनम् विमोचनमेव विमोचनमिति विमोचनम् एव तत् तच्छन्दागुंसि छन्दागुंस्येव एव तत् तद्विमोकम् विमोकं यन्ति विमोकमिति विमोकम् यन्त्युभयतो ज्योतिषा उभयतो ज्योतिषा यन्ति उभयतो ज्योतिषेत्युभयतः ज्योतिषा यन्त्युभयतः षडहेन यन्ति षडहेनेति षट् अहेन सुवर्गमिति सुवर्गम् लोकं यन्ति यन्ति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्त्यासते आसते केन केन यन्ति यन्तीति इति देवयानेन देवयानेन पथा देवयानेनेति देवयानेन पथेति इति ब्रूयात् ब्रूयाच्छन्दागुंसि छन्दागुंसि वै वै देवयानः देवयानः पन्थाः देवयान इति देवयानः पन्था गायत्री गायत्री गौः ज्योतिः ज्योतिर्वै वै गायत्री गायत्री गौस्त्रिष्टुग त्रिष्टुगायुः आयुर्जगति जगति यत् यदेते एते स्तोमाः स्तोमा भवन्ति भवन्ति देवयानेन देवयानेनैव देवयानेनेति देवयानेन एव तत् तत्पथा तथा यन्ति यन्ति समानम् समानगो साम साम भवति भवति देवलोकः देवलोको वै देवलोक इति देवलोकः वै साम साम देवलोकात् देवलोकादेव देवलोकादिति देवलोकात् एव यन्ति यन्त्यन्यान्याः अन्यान्या अचः अन्यान्या इत्यन्याः अन्याः अचो भवन्ति भवन्ति मनुष्यलोकः मनुष्यलोको वै मनुष्यलोक इति मनुष्यलोकः वार्तः अचो मनुष्यलोकात् मनुष्यलोकादेव मनुष्यलोकादिति मनुष्यलोकात् एवान्यमन्यम् अन्यमन्यम् देवलोकम् अन्यमन्यमित्यन्यम् अन्यम् देवलोकमभ्यारोहन्तः देवलोकमिति देवलोकम् अभ्यारोहन्तो यन्ति अभ्यारोहन्त इत्यभि आरोहन्तः यन्त्यभिवर्तः अभिवर्तो ब्रह्मसामम् अभिवर्त इत्यभिवर्तः ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्म सामम् भवति स्वर्गस्य स्वर्गस्य लोकस्य स्वर्गस्येति स्वर्गस्य। लोकस्याभिवृत्यै अभिवृत्याभिजित् अभिवृत्या इत्यभिवृत्यै अभिजिद्भवति अभिजिदित्यभिजित् भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवर्गस्य लोकस्याभिजित्यै अभिजित्यै विश्वजित् अभिजित्या इत्यभिजित्यै विश्वजिद्भवति विश्वजिदिति विश्वाजित् भवति विश्वस्य विश्वस्य जित्यै जित्यै मासि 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 पृष्ठानि मासि मासीति मासि मासि पृष्ठान्युप उपयन्ति यन्ति मासि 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 मास्यधिग्राह्या मासि मासीति मासि मासि अधिग्राह्या गृह्यन्ते अधिग्राह्या इत्यधिग्राह्या गृह्यन्ते मासि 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 मास्येव मासि मासीति मासि मासि एव वीर्यम् वीर्यं दधति दधति मासां मासां प्रतिष्ठित्यै प्रतिष्ठित्या उपरिष्टात् प्रतिष्ठित्या इति प्रतिष्ठित्यै उपरिष्टान् मासां मासां पृष्ठानि पृष्ठान्युप उपयन्ति यन्ति तस्मात् तस्मादुपरिष्टात् उपरिष्टादोषधयः ओषधयः फलम् फलं गृह्णन्ति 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 श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ओम्। ఓం.